प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसगामिनी पंचमं च जगन्माता षष्ठं चैव तु पार्वती सप्तमं कालरात्रि च अष्टमं ब्रह्मचारिणी नवमं च मृगाक्षी च दशमं ब्रह्मपुत्रिका एकादशं च वाग्वाणी द्वादशं वरदाम्बिका द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्मै सरस्वती माता षण्मासात् सिद्धिदा भवेत् इति श्रीविद्यावर्धक श्रीसरस्वती स्तोत्रम् सम्पूर्णं सन्मङ्गलानि भवन्तु।